Hari Om Namaste. Third day revision of Srimad Bhagavata Mahapuranam, first Skandam, second chapter, shlokas from 32 to 34, third chapter, shlokas from 1 to 24. Yatha hyavahito vannihe darushvekasvayonisho naneva bhati vishvatma bhuteshu cha तथा पुमान् असौ गुणमयैर्भावैः भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यं नरादिषु इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने द्वितीयोऽध्यायः। ॐ श्रीहरे नमः। ॐ श्रीहरये नमः। ॐ श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ श्रीमद्भागवते महापुराणे प्रथमस्कन्धे तृतीयोऽध्यायः। ॐ श्रीहरे नमः। ॐ श्रीहरये नमः। ॐ श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलम् आदौ लोकसृक्षया यस्यां भसि शयानस्य योगनिद्रां वितन्वतः नाभिह्रदाम्बुजादासीत् ब्रह्मा विश्वसृजां पतिः यस्यावयवसंस्थानैः कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितं पश्यन्त्यदो रूपमदभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं सहस्रमूर्ध श्रवणाक्षिनासिकं सहस्रमौल्यम्भर कुण्डलोल्लसत् एतन्नानावताराणां निधानं बीजमव्ययं यस्यां शांशेन सृज्यन्ते देवतिर्यं नरादयः स एव प्रथमं देवः कौमारं सर्गमास्थितः चचार दुश्चरं ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायास्य रसातलगतां महीम् उद्धरिष्यन्नुपादत्त यज्ञेशः सौकरं वपुः तृतीयं ऋषिसर्गं च देवर्षित्वमुपेत्य सः तन्त्रं सात्वतमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकलासर्गे नरनारायणावृषि भूत्वात्मोपशमोपेतम् अकरोद्दुश्चरं तपः पञ्चमः कपिलो नाम सिद्धेशः कालविप्लुतं प्रोवाचासुरये साङ्ख्यं तत्त्वग्रामविनिर्णयम् षष्ठे अत्रेरपत्यत्वं वृतः प्राप्तो नसूयया आन्वीक्षिकेमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकूत्यां रुचेर्यज्ञोऽभ्यजायत स यामाद्यैः सुरगणैः अपात्स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभेर्जातौ रुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रमनमस्कृतं ऋषिभिर्याचितो भेजे नवमं पार्थिवं वपुः दुग्धे मामोषधीर्विप्राः तेनायं स उषत्तमः रूपं स जगृहे मात्स्यं चाक्षुषोद्धति सम्प्लवे नाव्यारोप्य महीमय्याम् अपाद्वैवस्वतं मनुं
सुरासुराणामुदधिं मथ्नतां मन्दराचलं दध्रे कमठरूपेण पृष्ठ एकादशे विभुः धान्वन्तरं द्वादशमं त्रयोदशममेव च अपाययत् सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितं दधारकरजैर्वक्षः येरकां कटकृद्यथा पञ्चदशं वामनकं कृत्वा गादद्वरं बलेः पदत्रयं याचमानः प्रत्यादित्सुस्त्रिविष्टपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्त कृत्वः कुपितो निक्षत्रामकरोन्महीं ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरो शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्यचिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याण्यतः परम् एकोनविंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवानहरद्भरं ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्ना जनसुतः केकटेषु भविष्यति। हरिः ओम्।